नास्ति मात्री समाछाया, नास्ति मात्री समागतिः, नास्ति मात्री समं त्राणं, नास्ति मात्री समाप्रपा। प्रियाः श्रोतारः, भूयांसि नमांसि, अहमस्मि निधि झा। स्वागतमत्र भवतां भवतीनां च संस्कृत साप्ताहिक्याः अभिनवे अस्मिन् अंके। जानन्ति एव भवन्तः यत् संस्कृत भाषा संस्कारयुक्ता परिष्कृता भाषा। उक्तं च जानाति विविधाः भाषाः, जानाति विविधाः कलाः, आत्मानमेव न जानाति यो न जानाति संस्कृतम्। अस्यामेव भाषायां सुसंस्कृत जीवनस्य निर्माणाय जीवनादर्शानां शिक्षाप्रदाने नैकानि सुभाषितानि समाहितानि। खिन्नं चापि सुभाषितेन रमते स्वीयं मनः सर्वदा इति कृत्वा प्रथमं शृण्मः तावत् जीवनमूल्यख्यापकं शिक्षाप्रदम् एकं सुभाषितम्। तदिदं प्रस्तौति मम सहयोगी डॉक्टर रूपलाल शर्मा वर्यः। अलसस्य कुतो विद्या, अविद्यस्य कुतो धनम्, अधनस्य कुतो मित्रम्, अमित्रस्य कुतः सुखम्। अर्थात आलसी व्यक्ति को विद्या कहाँ, विद्या विहीन को धन कहाँ, धन विहीन व्यक्ति का मित्र कहाँ और मित्र विहीन व्यक्ति को सुख कहाँ। भाव यह है कि जीवन में इंसान को यदि कुछ प्राप्त करना है तो सबसे पहले उसे अपनी आलस्य की प्रवृत्ति को छोड़ देना चाहिए। अयि भगवद् रस रसिक प्राणभूताः, सम्प्रति कालोऽस्ति प्रसंग प्रभागस्य, तच्च हृदया आह्लादक स्वरेण श्रावयति नरेन्द्र दत्त सेमवालः। प्रातः स्मरामि रघुनाथ मुखारविन्दम्, मन्दस्मितम् मधुरभाषि विशालभालम्, कर्णावलम्बिचलकुण्डलशोभिगण्डम्, कर्णान्तदीर्घनयनम् नयनाभिरामम्। नित्यं भजामि रघुनाथ करारविन्दम्, रक्षोगणाय भयदम् वरदम् निजेभ्यः। यद्राजसंसदि विभज्य महेश चापम्, सीताकरग्रहणमङ्गलमापसद्यः। अहो दिव्यम्, धन्याः वयं भगवतः श्रीरामस्य हृदयाह्लादकरं स्तोत्रम् आस्वाद्य। अथ देश विदेशीय वृत्तजातं विना संस्कृत साप्ताहिकी इति कार्यक्रमः मन्ये अपूर्णः एव। अतः प्रस्तूयन्ते तावत् देशीयाः वैदेशीयाः च मुख्याः वार्ताः। नानाविध घटनाक्रमान् समादाय समुपस्थिता अस्ति अस्मदीया सहयोगिनी डॉक्टर सुषमा शर्मा वर्या। प्रधानमन्त्रिणा नरेन्द्र मोदिनोक्तं यत् प्रविधि देशस्य विकासाय महती आवश्यकी वर्तते। राष्ट्रिय प्रविधि दिवसावसरे बहवः वैज्ञानिक परियोजनाः राष्ट्राय समर्पिताः सन्ति। देशे साम्प्रतं यावत् 5 कोट्यधिक जनाः अटल पेंशन योजनया सम्पृक्ताः सञ्जाताः। पाकिस्तान देशे सर्वोच्च न्यायालयेन पाकिस्तान तहरीक ए इंसाफ इति पार्टी दलाध्यक्षस्य इमरान खानस्य निग्रहणम् अवैध प्रतिपादितमस्ति।
ऋतुविभागेन संसूचितं यत् चक्रवात मोखा इति नामधेयः झञ्झावातः बंगालखात्याः दक्षिणपूर्वे अतिभीषणरूपेण सम्प्रसारितोऽस्ति। प्रमुख रक्षाध्यक्षेण जनरल अनिल चौहानेन विशेष सैन्यबलानि अनुकरणीय प्रदर्शनाय सम्मानितानि सन्ति। अयि शास्त्र प्रपञ्च महोदधी निमज्जनकराः सुरभारती समर्चकाः ज्ञानार्जन ज्ञान प्रसार कर्म तत्परा ज्ञानवयोवृद्धाः सुधियः श्रोतारः। सम्प्रति अनुचलामः ज्ञान विज्ञान प्रभागं प्रति। अद्य अतिथिरूपेण समुपस्थितः अस्ति ज्ञानानन्द स्वामी महोदयः, यः सम्प्रति DAPS इति स्वामीनारायण अनुसन्धान केन्द्रे सहायक निदेशकः रूपेण कार्यरतः अस्ति। संवादं च अमुना समं साधयति अस्मदीय सहयोगी सुनील जोशी। अद्य अस्माभिः सह आकाशवाण्यां संवादार्थं समुपस्थिताः सन्ति पूज्याः ज्ञानानन्द स्वामिनः। सादरं प्रणामाञ्जलिः निवेद्यते, सुस्वागतं च क्रियते भवतां यतिचरणानाम्। अत्र विचार सम्प्रेषणाय आमन्त्रणं दत्तं, तदर्थं श्री सुनील जोशी महोदयानां तथैव आकाशवाणी प्रसार माध्यमे कार्यकराणाम् आभारदर्शनं विज्ञाप्य विनीतोऽहं नमस्कारः। स्वामिनः सद्य एव दिल्लीस्थे अक्षरधाम्नि सम्पूर्णात् भारतात् कविवराः जाताः एकत्रिताः। किमासीत् प्रयोजनं विशेषम् इति सर्वादौ प्रकाशयन्तु कृपया। साम्प्रते दिल्लीस्थे अक्षरधाम्नि एकं विशिष्टं कविसम्मेलनं केशव काव्य कलरवः इति नाम्ना अभवत्। न केवलं भारतवर्षस्य विविधप्रान्ततः कविवराः अस्मिन् कार्यक्रमे सहभागिनः आसन्, परन्तु केचन विदेशी कविवराः अपि कार्यक्रमे सहभागिनः आसन्। को विशेषः अस्मिन् कार्यक्रमे भारतवर्षे बहूनि काव्यसम्मेलनानि भवन्ति, किन्तु तत्र प्रायशः ये प्रसिद्धाः वरिष्ठाः कवयः एव प्रस्तुवन्ति, किन्तु ये नवीनाः नवोदिताः कवयः सन्ति तेषां कृते प्रायः कुत्रापि मञ्चः न दृश्यते। अत्र अक्षरधामस्थ BAPS स्वामीनारायण शोध संस्थानद्वारा नूतन नवोदितानां कवीनां कृते मञ्चः प्रदत्तः। भवन्तः जानन्ति, यद्यपि अक्षरधाम मञ्चः तु अन्ताराष्ट्रिय मञ्चः, अत्र प्रस्तुतिं कृत्वा सर्वे नवोदिताः कवयः गौरवान्विताः अभवन्। अत्र कविसम्मेलनस्य द्वितीय विशेषता अपि अस्ति। सम्पूर्ण कविसम्मेलनम् आध्यात्मिक विषयम् अधिकृत्य आयोजितम्। आध्यात्मिकाः विषयाः यथा गुरोः आवश्यकता, गुरुनिष्ठा, गुरोः स्वरूपं, तत्पश्चात् भगवान्, सर्वकर्ता, सर्वोपरि, दयासागर, आत्मनिष्ठा, परमात्मनिष्ठा, एवं च सांख्यदृष्टि इत्यादयः। प्रायः लोकानां भ्रान्ति विद्यते यद् नूतनेषु कविषु काव्यतत्त्वं न भवति, किन्तु अस्मिन् सम्मेलने ज्ञातं यत् तेषां सरले काव्ये अपि गहना आध्यात्मिक विचाराः आसन्। स्वामिनः अहं ज्ञातवान् यत् भवद्भिः गुजरातस्य सारङ्गपुरस्थे गुरुकुले संस्कृतस्य अध्ययनं गुरुसपर्या च विहिता। कथं संस्कृताध्ययनस्य परम्परा तत्र विराजते साम्प्रतम्? गुरुकुल शिक्षण प्रणाली न केवलं भारतवर्षस्य अपि तु विश्वाखिलस्य प्राचीनतमा शिक्षण प्रणाली विद्यते। मम महद्भाग्यं यद् गुर्जर प्रान्तस्थे बोटाद जनपदे सारङ्गपुरे गुरुकुले अध्ययनस्य अवसरः प्राप्तः। ब्रह्मस्वरूप गुरुप्रमुख स्वामी महाराजानां प्रेरणया तत्र आजीवन ब्रह्मचारिणां कृते तथैव अन्य विद्यार्थिनां कृते अध्ययनस्य बृहत् केन्द्रं स्थापितम्। तत्रस्थ BAPS स्वामीनारायण संस्कृत महाविद्यालयः सोमनाथ संस्कृत विश्वविद्यालयतः सह सम्बद्धः। पाठ्यक्रमे अन्य विषयैः सह मुख्य विषयरूपेण स्वामीनारायण वेदान्तस्य अध्ययनं भवति। स्वामीनारायण भाष्यकारः महामहोपाध्याय भद्रेश्वर स्वामिनः अपि तत्र पाठयन्ति। अन्ये तेजस्विनः पंडिताः च साधवः न्याय, वेदान्त, व्याकरण, पुराण, साहित्य शास्त्राणि अपि पाठयन्ति। गुरुकुले अध्ययनेन सह स्वावलम्बनस्य उपरि अपि भारः प्रदत्तः। विद्यार्थिनः प्रतिदिनं निर्धारित सेवां कुर्वन्ति। मन्दिरे भगवतः पुष्पहारस्य सेवा, पाकशाला सेवा, स्वच्छता सेवा इत्यादि सेवा अपि पाठ्यक्रमस्य अविभाज्य अङ्गं विद्यते। वर्तमान BAPS संस्थायाः गुरुवर्याः महन्त स्वामी महाराजः अपि विद्यार्थिनां सर्वाङ्गोत्कर्षे सदैव प्रयासरतः। सदाचारी जीवन निर्माणे गुरुकुल शिक्षण पद्धतेः महती आवश्यकता विद्यते। अस्मिन् साम्प्रते आधुनिककाले पाठ्यक्रमस्य निर्धारणे
पाठ्यक्रमस्य जीवने तत्र उपयोगः भवेत् इति सर्वं गुरुकुले सम्यक्तया सर्वे पाठयन्ति। स्वामिनः भवन्तः सम्प्रति दिल्लीस्थस्य स्वामिनारायणानुसन्धान केन्द्रस्य सहायक निदेशकाः सन्ति। कथं शास्त्र संरक्षणं क्रियते केन्द्रेण अनेन उत वा BAPS इति संस्थया, कृपया बोधयन्तु विषये अस्मिन्। दिल्लीस्थ BAPS स्वामिनारायण शोध संस्थानं न केवलं भारतदेशे अपि अमेरिका, इंग्लैंड, ऑस्ट्रेलिया, केन्या इत्यादिषु देशेषु अपि कार्यरतम्। गुरुवर्याणां प्रमुख स्वामी महाराजानां दीर्घदृष्टिः आसीत् यद् अस्माकं प्राचीनशास्त्राणां सम्यक् संरक्षणं भवेत्। ते जानन्ति स्म यद् भारतवर्षस्य चेतना शास्त्राणि, भारतदेशस्य आत्मा शास्त्राणि, यद् ज्ञानम् अद्य सर्वत्र प्रवर्तितं दरीदृश्यते, लौकिकं वा आध्यात्मिकं, तस्य मूलं तु वेदादिशास्त्रम्। अतः शास्त्र संरक्षणेन अस्माकं परम्परा, संस्कृति सर्वं रक्षितं भवति। तस्मात् कारणात् आधुनिकयुगे शास्त्राणां रक्षणं, प्रबोधनम्, उज्जीवनं सरलरूपेण स्यात्। तद्हेतुना इति शोधसंस्थानद्वारा विविधाः पाठ्यक्रमाः परिचाल्यन्ते, यथा गीता अध्ययनं, सत्संगदीक्षा अध्ययनं, ब्रह्मविद्या अध्ययनम् इत्यादि। एते पाठ्यक्रमाः ऑनलाइन माध्यमेन अपि उपलब्धाः। परं च प्राचीनशास्त्राणाम् अनुवादः हिन्दी भाषायां, गुजराती भाषायां, आङ्ग्लभाषायां, तत्पश्चात् शास्त्राणां प्रवचनानि, प्राचीनहस्तप्रतानां संरक्षणं, तथैव ये विद्यार्थिनः शोधप्रबन्धं लिखन्ति, ये PhD छात्राः सन्ति, तेषां कृते अपि विशेष मार्गदर्शनस्य व्यवस्था अत्र क्रियते। स्वामिनः भवद्भिः संस्कृतस्य उन्नत्यै स्वकीयं विशिष्टं योगदानम् अस्ति प्रदत्तं, यद्धि निश्चयेन अस्माकं कृते वर्तते पथप्रदर्शकम्। आकाशवाणी पक्षतः अस्य संवादस्य कृते भवद्भ्यः धन्यवादाः। नमो नमस्ते। अस्माकं गुरवः महन्त स्वामी महाराजाः कथयन्ति, संस्कृति शास्त्राणाम् अध्ययनं न केवलं लौकिकलाभप्रदम् अपितु आध्यात्मिकलाभप्रदम्। अतः सदैव शास्त्राणाम् अध्ययनं कर्तव्यम्। ये जनाः संस्कृतिमार्गे एवं च शास्त्रमार्गे चलन्ति, यद्यपि तत्र विघ्नाः आगच्छन्ति, अवरोधः आगच्छति, किन्तु तत्र पुनः बोधः स्यात्, पुनः तेषां जागरणं भवेत्। एवं च शास्त्रेषु अपि लिखितं, ऋते ज्ञानान्न मुक्तिः। अतः एव शास्त्रतः ज्ञानं भवति, एवं च जीवने उत्कर्षः अपि भवति। एवं च भविष्यत्काले ये जनाः अस्मिन् क्षेत्रे चलन्ति, तेषां सर्वेषाम् उत्कर्षः स्यात् इति अहं प्रार्थये। सर्वेषां कृते शुभकामना। नमो नमः। प्रियांसः श्रोतारः, मन्ये ज्ञानवर्धकं साक्षात्कारं श्रुत्वा भवन्तः नितराम् आह्लादम् अनुभूतवन्तः स्युः। अहं विश्वसिमि यत् एषः संवादः निश्चप्रचं युवजनेषु सर्जनात्मकतान्वर्धनाय प्रेरणादायकः सिद्ध्येत्। अयि मे प्रिय बान्धवाः, आयान्तु तावत् संस्कृत दिग्दर्शन प्रभागे, यत्र विश्वस्मिन्नपि विश्वे संस्कृत संरक्षणाय संवर्धनाय च अविच्छिन्न रूपेणाधुनिके जगति अनुष्ठितानां कार्यक्रमाणां विषये सविस्तरं संसूचयति अस्मदीयः सहयोगी सुरेश चन्द्र शर्मा वर्यः। नवदेहलीस्थे जामिया मिलिया इस्लामिया विश्वविद्यालये 15 दिवसीयः संस्कृत सम्भाषण शिबिरः मे मासस्य 11 दिनाङ्के पूर्णतां गतः। एषः संस्कृत सम्भाषण शिबिरः जामिया मिलिया इस्लामिया विश्वविद्यालयस्थस्य संस्कृत विभागस्य अथ संस्कृत भारती देहली प्रान्तस्य च संयुक्त तत्त्वावधाने समायोजितः। संस्कृत सम्भाषण समारोपण सत्रे संस्कृत भारत्याः प्रान्त मन्त्री देहली संस्कृताध्यापकस्य श्रीमान् देवकी नन्दन महोदयः विशिष्टातिथि रूपेण अथ संस्कृत भारत्याः उत्तर क्षेत्र मन्त्री श्री लाल बहादुर शास्त्री राष्ट्रिय संस्कृत विश्वविद्यालयस्य धर्मशास्त्र विभागाध्यक्षः प्रोफेसर यशवीर सिंह महोदयः मुख्यातिथि रूपेण समुपस्थितः। एतस्मिन् संस्कृत सम्भाषण शिबिरे संस्कृत भारत्याः डॉक्टर सुमित महोदयः वर्ग शिक्षक पदं सभाजितवान्।
बालकाः सर्वदा उदार सरल स्वभावाः प्रसन्न हृदयाः कथा प्रेमिणः भवन्ति। अतः तान् बालकथाभिः आनन्दयितुम् उपतिष्ठते डॉक्टर साधना शर्मा महोदया। बालाः, अद्य अहम् एकां कथां श्रावयामि। कथायाः शीर्षकः अस्ति कुशलः वृद्धः। एकः वृद्धः आसीत्। सः क्षुधितः आसीत्। समीपे एकः आम्रवृक्षः आसीत्। वृक्षस्य समीपम् अगच्छत्। वृक्षे अनेकानि फलानि अपश्यत्, किन्तु अचिन्तयत्, अहो, अहं वृद्धः, मम शरीरे शक्तिः नास्ति। वृक्षः उन्नतः अस्ति, कथम् उपरि गच्छामि, कथं फलं प्राप्नोमि। उपरि वानरः अपि आसन्। वृद्धः एकम् उपायम् अकरोत्। सः पाषाणखण्डान् स्वीकृत्य अक्षिपत्। वानराः कुपिताः अभवन्। कुपिताः सन् तेऽपि फलानि अक्षिपन्। वृद्धः तानि फलानि स्वीकृत्य सन्तोषेण अखादत्। अत एव बालाः उपायेन सर्वं सम्भवम्। अहो, रसभरित कथामाकर्ण्य अवश्यमेव बालाः आनन्दिताः भविष्यन्ति इति आशासे। अयि भाषाशास्त्र भिषजः श्रोतारः, एकं भारतं श्रेष्ठं भारतम् इत्यस्मिन् मम सहयोगिनी मुदिता वेतालः प्रस्तौति संस्कृत हिन्दी सिन्धी भाषासु कानिचन वाक्यानि। प्रथमं वाक्यमस्ति भारतस्य दक्षिण भागे केरलमस्ति। पहला वाक्य है भारत के दक्षिण भाग में केरल राज्य है। सिंधी में भारत जे दक्षिण भाग में केरल राज्य आहे। द्वितीयं वाक्यमस्ति अस्य राजधानी तिरुवनंतपुरम अस्ति। दूसरा वाक्य है इसकी राजधानी तिरुवनंतपुरम है। सिंधी में हिणजी राजधानी तिरुवनंतपुरम आहे। तृतीयं वाक्यमस्ति अस्य पश्चिम भागे अरब सागरः अस्ति। तीसरा वाक्य है इसके पश्चिम भाग में अरब सागर स्थित है। सिंधी में हिणजी पश्चिम भाग में अरब सागर आहे। चतुर्थं वाक्यमस्ति पूर्व भागे वन संपदा पूर्णाः पर्वताः सन्ति। चौथा वाक्य है पूर्व भाग में वन संपदा से परिपूर्ण पर्वत स्थित है। सिंधी में पूर्व भाग में वन संपदाओं में पूरो पर्वत आहे। पंचमं वाक्यमस्ति केरल इति ईश्वरस्य स्वभूमिः अपि कथ्यते। पांचवा वाक्य है केरल को ईश्वर की अपनी भूमि भी कहा जाता है। सिंधी में केरल खे ईश्वर जी पेंजी भूमि चयो वेंदोआ। धन्यवादाः। अयि सुरभारती क्रान्तिकारिणः, सम्प्रति आन्वीक्षिकी प्रभागे वर्तमान सप्ताहे घटिताः अविस्मरणीयाः इतिहासगताः वृत्तान्ताः सविशेषं स्मर्यन्ते। तावत् श्रूयन्ताम्। मई मासस्य 9 दिनाङ्के आसीत् भारतमातुः सुपुत्रस्य शूरवीरस्य मेवाड़ राज्ञः महाराणा प्रतापसिंहस्य जन्मदिवसः। अस्मिन्नेव दिनाङ्के परिपाल्यते स्वतन्त्रतासेनानिनः समाजसेवकस्य अध्यापकस्य गोपालकृष्ण गोखले वर्यस्य जन्मदिवसः अपि। मई मासस्य 14 दिनाङ्के मातृदिवसः आमान्यते। गुरुणामेव सर्वेषां माता गुरुतरा स्मृता। अयि हितकाङ्क्षिणः सहृदयाः, अधुना च कार्यक्रम स्वभावानुगुणं कालोऽस्ति उपसंहरणस्य। अतः संस्कृत साप्ताहिक्याः एतं विशेषाङ्कं समापयितुम् अनुज्ञापयन्तु भवन्तः। संस्कृत साप्ताहिकी इति कार्यक्रम विषये भवन्तः स्वकीय विचारान् प्रकाशयितुम् अर्हन्ति। एतदर्थम् अस्माकम् ईमेल सङ्केतः अस्ति sanskritasaptahiki@gmail.com। सप्ताहानन्तरं नवीनवार्ताभिः नवोल्लासेन च पुनर्मिलिता स्मः। भवेत् तावत् शुभं मङ्गलम्।